श्रीसूर्यकवचं श्रीष्वमनिशार्धूले सूर्यस्य कवचं शुभं शरीरारोग्यतं दिव्यं सर्वसौभाग्यदायकं ते दीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतत् उदीरयेत्। शिरो मे भास्करः पातु ललाटं मे मिदद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं कर्मकणिः पातु वदनं वेदवागनः जिह्वां मे मानतः पातु कण्ठं मे सुरवन्दितः स्कन्दौ प्रभाकरः पातु वक्षः पातु जनःप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा पूर्जपत्रके दधाति यः करे तस्य वचकाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।